मुनित्रय प्रार्थना। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्या संप्रदाय प्रवर्तकेभ्यो मुनिभ्यो महद्भ्यो गुरुभ्यः। We will continue the Lung Prakaranam in this class also. We have finished with Ksa. Chilehe Ksa iti adeshasya karyani samaptani. Idanim Pradhama Sutrat arabhya kanichana sutrani yavat Chilehe Chang iti adesho bhavati. Purva muktam maya चिली लुंगी इति सूत्रेण लुंग लकारे चिली इति प्रत्ययो भवति। चिलेः पंच आदेशाः भवन्ति सिच् इत्यादयः। We have finished सिच् and क्सा. Now we have entered चंग. 3148 नि श्री द्रु श्रुभ्यः कर्तरि चंग लुङि च्लेहे इति अनुवर्तनम्। नि इति प्रत्ययस्य स्वरूपम् निजन्तधातुभ्यः इत्यर्थः। निच् we have already explained earlier. निच् means हेतुमत् निच् इति पूर्वसूत्रमुक्तम्। प्रयोजकस्य निच् भवति। निच् प्रत्ययान्ताः न्यन्ताः न्यन्तेभ्यः धातुभ्यः इत्यर्थः। The remaining are dhatus here. Sri, Dru, Sru. These three are dhatus. Sri sevayam, Srinya sevayam, to serve. Dru gatau, gacchardhakaha. Sru gati, gacchardhaka eva. श्री इत्यस्य सेवा इति अर्थे भवति श्रेयति श्रेयते इति रूपाणि भवन्ति लट्लकारे। द्रु अस्य द्रवति इति रूपं भवति लट्लकारे। श्रु इत्यस्य स्रवति इति रूपं भवति। एतेभ्यः धातुभ्यः कर्तृवाचके कर्त्रर्धे चिलेहे चंग इति आदेशो भवति। अत्र चंगः कानिचन विशेष कार्याणि वर्तन्ते। चेङि इति सूत्रेण अंगस्य द्वित्वं भवति। अत्र अंगं नाम धातुरेव, धातोः द्वित्वं भवति। चंग मध्ये चकारः इत्वं स्वरार्थः, नकारः गुणवृद्धि निषेधार्थः। चंग practically this results only in akara. When chakara and nakara is removed, it remains only akara. Now we will take up one by one the udaharanani. Pradhamam nyantebhyah dhatubhyah चिलेः चंग आदेशः. We will take the, for example, we will take डुक्री करणे तस्मात् निचि. तस्मात् चिलेः चंग आदेशः. कृ इति धातुः तस्मात् निच् नि. Then चंग. कृ when you apply ni on that नित्वात् वृद्धिर्भवति. कृ कार भवति. नी मीन्स ई.
कारी इति भवति. कारी प्लस चङ्. नेर् अनिटि इति सूत्रेण अत्र नेः लोपः. तो when e disappears, कार प्लस चङ्. अत्र एकं विशेषकार्यं वर्तते. नौ परे चङि, नौ चङि परे उपधायाः ह्रस्वः अङ्गस्य इति कार्यम्. अत्र उपधा ह्रस्वत्वं प्राप्तम्. दट् मीन्स् कार् इत्यत्र उपधा आकारः, आकारस्य ह्रस्वत्वं भवति इति एतेन सूत्रेण. चङ् इति द्विर्वचनमपि प्राप्तम्. So when dirvachanam and upada hraswatvam are both obtained here, paratvat upada hraswatvam eva, because upada hraswatva sutram paratvat bhavati. Ita purvameva changi iti ditva karyam asit, ditva karyam cha upada hraswatvam cha upada hraswatvam eva tat param vartate. विप्रतिषेधे परम कार्यमिति परिभाषया एतदेव कार्यं प्रथमं भवति. So when you take out the hraswa, when you make the upadha akarah hraswa, it becomes kar. Kar plus chang. Tataha dirvachanam. Kar is to be reduplicated. Kar plus chang. Now यत् कार्यं कृतं तत् स्थानिवत् भवति. द्विर्वचने अचि इति सूत्रेण तत्र तस्य स्थानिवत्वम्. तर्हि when द्विर्वचनम् is accomplished, then again the avikruta dhatu rupam kru will appear again. So the abhyasa will be kru, kar plus chang, kru kar plus chang. अत्र अभ्यास कार्याणि भवन्ति. कृ इति ऋकारः, उरत् इति सूत्रेण ऋकारात् ऋकारस्य अकारादेशो भवति अभ्यासस्य. सो दिस विल बिकम कर्. ऋकारात् अकारः. अकारः रेफपरत्वेन आगच्छति. उरण्ड्रपरः इति सूत्रेण अकारः रेफपरत्वेन आगच्छति. ऋकारस्थाने यद् अकारः वर्तते तद् रेफपरत्वेन आगच्छति. It becomes ar. Kar. Atra haladisheshaha iti krutam chet ka shikshyate. Refa will go, disappear, ka will remain. Ka is abhyasa. Dhatuhu kar. Ka kar plus chang. Atra abhyasa karyani itopi bhavanti. कुहोश्चुः अभ्यासस्य कवर्गस्य हकारस्य च चवर्गादेशो भवति. अत्र का इत्यस्य चा भवति एतेन सूत्रेण. देन सन्वत् लघुनि चङि इति सूत्रेण चङि परे लघुनि कार्याणि अभ्यासस्य कार्याणि सन्वत् भवति इत्युक्तम्. सन्वत् मीन्स सन् कार्येषु एकः विशेषः वर्तते. इत्वम् अभ्यासस्य इत्वं भवति. So when you adopt this itvam here, it will become ka has become cha. Itvam chi. Abhyasa will become chi. Dirgho lagho iti sutrena atra ikarasya punaha dirghah bhavati. Chi, the abhyasa will remain, will result in chi. Then kar plus chang. Chang is akara. Tasmat sarvadhatuka ting. Purvam adagamaha. Lung lakare dhatoho purvam adagamaha bhavati. Then the final rupam will be adagamaha, chi abhyasaha, kar plus chang. Chang is a, and then t. Achikarat iti rupam bhavati. Then we will take up the other dhatus also. Sriya sevayam. Asya dhatoho kartari lungi chlehe changadesho bhavati. Then we will take up the rupa prakriya.
श्री इति धातुः तस्मात् लुङ् अडागमः अ श्री देन् चङि कृते द्वित्वम् अ श्री श्री चङ् एंड त इतश्च इति ति इत्यस्य इकारः गच्छति त शिष्यते अभ्यासकार्याणि भवन्ति अत्र अभ्यासः श्री इति हलादिशेषः रेफः गच्छति शी शिष्यते अत्र चङ् वर्तते श्री इति धातोः अनन्तरं चङ् वर्तते अत्र गकारात्वात् गुणनिषेधो भवति श्री इत्यस्य गुणः न भवति देन् आ श्री आ सी श्री आ चङ् इस् आ त अत्र श्री इत्यस्य श्री इति इकारान्त धातुः तस्मात् परम् अकारः वर्तते अजादिप्रत्ययः वर्तते अचिस्नुधातु भ्रुवां योः इयङ् उवङ् वङ्गौ इति सूत्रेण इकारान्त धातोः इयङ्गादेशो भवति सो व्हेन यू डू इयङ्गादेशः ऑन श्री इट विल बिकम श्रिय आ सी इति अभ्यासः धातोः स्थाने श्रिय इयङ्गादेशः आ सी श्रिय प्लस आ चङ् आ त असिश्रियत् इति रूपं भवति असिश्रियस् मीन्स लुङ् लकारः पास्ट टेन्स सर्वड इत्यर्थः we take up the second dhatu dhru gatau here gati it specifically means to flow to melt away dravati iti rupam kartari lungi chlehe chang bhavati prakriya will be the same thing adagamaha dhru dhatuhu chang t ditvam a dhru dhru all the abhyasa karyani refah gacchati adu bhavati the abhyasaha will be first it was dhru when refa disappears it becomes du dhru plus a this is ukaranta dhatuh अचिस्नु धातु भ्रुवां योः इयङ्गुवङ्गौ इति धातु इति सूत्रेण उकारान्त धातोः उवङ्गादेशो भवति अचिपरे अजादि प्रत्ययेषु परेषु देन इट बिकम्स ध्रुव आ दु ध्रुव प्लस चङ् प्लस त अदुध्रुवत् दिस इज द फाइनल रूपम अदुध्रुवत् अदुध्रुवत् मीन्स इट हैज मेल्टेड अवे it had flown so also sru gatau this also means the same thing to flow sravati melt away kartad lungi chilehe chang bhavati same karyani adagamaha ditvam then uvangadeshah etc etc asusruvat iti rupam bhavati asusruvat means it had melted away. Then all these things it has been told that the chilehe changadeshah kartrarthe kartruvachake bhavati. Why this is kartruvachakam? What happens if karmavachakam is taken? We will take karmani chang na bhavati tarhi chang bhavati na bhavati chet utsargah eva punah agacchati utsargah prathamam chili ityasya sichiti arabhya आदेशाः उक्ताः सिचः अपवादत्वेन क्सा चङ् अङ् इत्यादयः उक्ताः when those adeshas are not implemented then sich will appear again so krudhatoh upasargah utsargah sich eva agacchati krudhatoh nichi nyantat karmani rupam vadamah क्रू प्लस निच नित्वात् वृद्धि कारी अकारी प्लस सिच प्लस ता अत्र बिकॉज ऑफ दिस नेर अनिटी इति कार्यम हियर अकारी प्लस सिच प्लस ता इति स्थिते
अत्र प्रथम पुरुष एकवचने ता इति प्रत्ययः बिकॉज कर्मणि आत्मनेपदमेव भवति ता आतां च इति आत्मनेपद प्रत्ययः प्रथम पुरुष एकवचनं ता तर्हि all these things all these above said the process before we have explained all this will appear again gunaha ayadeshaha idagamaha sichaha sattvam ityadi akara ishta iti rupam bhavati kru ityasya gunaha bhavati because sich is following sichaha idagamaha bhavati gunena ayadesho bhavati sattvam bhavati I idagamaha plus s is इनको आदेश प्रत्ययो इति सूत्रेण सकारस्य सकारः अकार इष्ट इति प्रथम पुरुष एकवचन आत्मनेपद रूपम कर्मणि यन्तात् कर्मणि अकार इष्ट इति एकवचन रूपम अकार इष् आताम इति द्विवचन रूपम अकार इषता इति बहुवचन रूपम in the shastra he has given an example for this dvivachana rupam akara isatam katau devadattena. That means 2 mats had been got prepared by Devadatta. Now there is a vartikam in this sutra. Kamer upasankhyanam. Kam dhatorapi atra upasankhyanam bhavet. Tadapi vaktavyam atra ityarthaha. Kamu kantau. Kamayete iti latrupam. Kantau means इच्छति इत्यर्थः अस्मात् कम धातोः कर्तरि लुङि च्लेः चङ् आदेशो भवति अत्र पूर्व कमेर् निङ् इति सूत्रेण आयादयः आर्धधातुके वा इति निङ् भावः उक्तः निङ् अभावोऽपि उक्तः प्रथमं विल टेक अप निङ् अभावः कम् इति धातुः लुङ् लकारः अडागमः कम् चञि परे कम् इत्यस्य द्विर्वचनं भवति अकम् कम् चङ् त कम् धातुः आत्मनेपद धातुः अकम् कम् चङ् त अत्र कम मकारः हलादि शेषः इति मकारः गच्छति का कुहोश्चुः इति ककारस्य चकारः so the abhyasa will become the shabda kam will become cha acha kam plus chang is akara nitvat gunavruddhi nishedhah so gunavruddhi will not come here अत उपधायाः इति वृद्धिर् न भवति तर्हि अच कम प्लस आ प्लस ता अचकमत इति रूपं भवति अचकमत मीन्स ही वांटेड ही डिजायर्ड निङ् पक्षे अत्र पुनः संवद्भावः भवति संवत् लघुनि चङ् परे इति सूत्रेण संवद्भावः अभ्यासस्य सन् कार्यं भवति इत्वं तर्हि अत्र अ कम् निङ् चङ् त इति स्थिते नेर् अनिटि इति नेर् लोपः अ कम् कम् अ त अत्र कम् इत्यस्य अभ्यासकार्याणि हलादिशेषः कुहोश्चुः संवत् इकारः ची कम् बिकम्स् ची दीर्घो लघोः इति तस्य दीर्घत्वं ची इति अचीकमत इति रूपं भवति अचकमत अचीकमत both mean the same thing. Now we will go to the next sutra. Vibhasha dhet svyoho kartari chlehe chang adeshah. Here we come across 2 dhatus. Dhet pane.
धेट् स्व्योः इति द्विवचनं, धेट् पाने इति एकः धातुः, ओ टु ओ स्वी इति धातुः गतिवृद्ध्योः. Mostly it is used for vruddhi only, getting swelled. एताभ्याम धातुभ्याम धेट् इति धातुः स्वी इति धातुः एताभ्याम धातुभ्याम च्लेः चङ् आदेशः कर्तरि विभाषा भवति इति सूत्रार्थः. अत्र धेट् पाने इति धातुः अत्र टकारः इत् भवति, धे भवति. अत्र आत् एच उपदेशे असिति इति कार्येण इति सूत्रेण धे इत्यस्य आत्वं भवति. धे बिकम्स धा. Now we will take up the रूपम. धेट् बिकम्स धा. लुङ् लकारः. चिलि चिलेः चङ्. अडागमः अ धा चङ् प्लस् ट. द्वित्वम् अ धा धा चङ् प्लस् ट. अभ्यासकार्याणि ह्रस्वः अध. दि अभ्यास विल बिकम ह्रस्वः. धा विल बिकम द ध. अभ्यासे चर्चा इति सूत्रेण जस्त्वं भवति, धकारस्य धकारः. सो दि अभ्यास विल बिकम द. अद धा प्लस चङ् प्लस त. अत्र आतो लोप इति च इति सूत्रेण धा इत्यस्य आकारस्य लोपः ध भवति. आफ्टर दैट चङ् एंड त अदधत् इति रूपं भवति. अदधत् मीन्स ही ड्रैंक. देन विभाषा उक्तं किल, तर्हि यदि चङ् न भवति उत्सर्गः सिच् भवति. अत्र सिच् पक्षे विभाषा ग्राध्येट् इति अन्यत् सूत्रं वर्तते. इति सिचः लुक् भवति विभाषा. सिच् इत्यस्य लुक् भवति विकल्पेन. लुकि कृते व्हाट इज दि रूपं विल सी. अडागमः धे इत्यस्य आत्वम् आधा सिच् प्लस् त इति स्थिते सिचः लोपः अधात् इति रूपं भवति. सिचः अलुकि पक्षे पक्षान्तरे तस्य लुक् न भवति, सिच् तिष्ठति. देन् दि रूपा विल बी अडागमः धा धातुः धा प्लस् स प्लस् त. यम रम नमातां सक् इति सक् इति आगमः. कस्मात् धा धातोः अधा सक् भवति. अनन्तरं सिच् अनन्तरं त. सिच् इत्यस्य इडागमः इ स्. त इति अपृक्त प्रत्ययः. अस्ति सिचो अपृक्ते इति सूत्रेण ईडागमः. सो दि रूपं विल बी लाइक दिस. अधा प्लस सक्, that means sa only, sakarah, adhas is eat. Then it will be ita iti iti sutrena itah parasya sichah iti pare lopaha. Sichah lopaha. Then it becomes a dha s I eat. I plus I savarna dirghah I bhavati. Adhasit iti rupam bhavati. So we have got two forms. Sich pakshe. Sichaha luki, sichaha aluki. Luki adhat iti bhavati. Sichaha bachantare sich bhave
अथासीत इति रूपं भवति. So earlier when chang is used, it is the rupam is adadhat. So finally we get three rupas: adadhat, adhat, adhasit iti. Now we will take up the svi dhatuhu. Shvayatehe chlehe vibhasa chang bhavati. Now we will take the prakriya. Svi tasmat lung. Chang pache. Hadagamah chlehe chang धातोः द्वित्वम् अभ्यासकार्याणि इयङ्गादेशः एतत् सर्वं कृतं चेत् इतश्च इति इकारस्य लोपः कृतश्चेत् अस्वि स्वी चङ् त भवति. अभ्यासकार्याणि असि स्वी स्वी इकारान्त धातुः अचिस्नु धातु भ्रुवां योः इयङ् उवङ्गौ इति सूत्रेण अत्र स्वी इत्यस्य इयङ्गादेशः स्वी स्वीय भवति. असिस्वीयत इति रूपम सर्वबडि इत्यर्थः. पक्षान्तरे यत्र चङ् न भवति तत्र सिच् भवति. किन्तु वित् द रिजल्टिंग फ्रॉम द नेक्स्ट सूत्र जृ स्तम्भु इत्यादि स्विभ्यश्च इति वक्ष्यमाण सूत्रेण अत्र सिचः अंग विभाषया भवति. सो in the case of non chang sich bhavati, sichah api vibhasa angadesho bhavati. So we will get sichah pache two shapes. Let us take first ang. Ang pache adagamaha svi plus ang t shvayate raha स्वयतेः अह अंगिपरे इति सूत्रेण स्वी धातोः अंगिपरे अकारादेशो भवति. सो स्वी बिकम्स श्व. तो आ प्लस स्वी प्लस अंग इति स्थिते आ श्व प्लस आ श्व प्लस आ अतो गुणे इति पररूपं भवति. अश्वत् इति रूपं भवति. दिस इज अश्वत् इति रूपं अंग पक्षे पक्षांतरे सिचेव भवति. सो सिचि कृते रूपम अडागमः स्वी इति धातुः तस्मात् सिचि प्लस त इडागमः ह्म्यन्त क्षण श्वस जागृ निश्वी एदिताम् इति सूत्रेण इडादौ सिचि परस्मैपदे परतः वृद्धेः निषेधः. अत्र वृद्धेः निषेधः. तेन सिचिति सिचि वृद्धि परस्मैपदेषु इति उक्त सूत्रेण अत्र वृद्धिः आवश्यकः भवति. किन्तु एतेन सूत्रेण वृद्धिः बाधितः. देन इट विल बी ओनली गुण. आ स्वी प्लस स्वी बिकम्स स्वे. अस्वे प्लस इस् प्लस त स्वे प्लस ई अयादेशो भवति. अश्वय इस् प्लस ईडागमः अस्ति सिचो अपृक्ते इति ईडागमः. अश्वय इस् ईत्. When you combine all these things, ita iti iti sichah lopah bhavati. Ashwaya it ashwayit iti rupam bhavati. So here we have got two rupas in the case of Sichi and one rupa in the case of Chang. If you put all together, all the three rupas together, it will become Asisviyat Chang Pache, Ashwat iti Ang Pache, Ashwayit iti Sich Pache. All these mean swelled ichartha. Etadapi Kartari iti Anurtam. So Karmani, this will not be the shape. Karmani kim bhavati? Karmani Chang adesho Changna. Yes. Chang adesho na bhavati. Then if Chang adesha is not there, you have got only Sichi. Then we will take up this Sich Pache Rupam, Kartari.
karmani, because kartari only, the rule lays down that the chang will come in kartari only. Now we will take karmani rupam, karmani udaharanam. Adagamaha dha plus idagama sahita sakaraha, no, dha plus sakaraha, adha plus sich plus atam iti dvivachana rupam. Atra sthaghor iccha iti kittu bhavati itcha bhavati, dha इच्छस्य धी भवति, अधि यक कर्मणि अधि य स आताम. अत्र लोपो व्योर वरि इति यकारस्य लोपः भवति. अधि प्लस स प्लस आताम आदेश प्रत्यययोः इति सूत्रेण सकारस्य सकारो भवति. अधिसाताम इति रूपं भवति. अधिसाताम गावौ वत्सेन इति वाक्य उदाहरणं. The two cows milk had been drunk by the calf इत्यर्थः. Now the next sutra and the coming sutra also, 31, 50 and 51, they pertain to Veda only, so we are not going to take them up. Next sutra is 3152. The sutra reads like this: Asyati vakti ghyatibhyo anga. So, with the last sutra, we have finished Chang Vidhanam. Now, Anga Vidhanam we are going to take up in the coming sutras. The first sutra of Anga Vidhanam is Asyati vakti ghyatibhyaha anga. Kartari lungi chlehe. अत्र चलेहे अंगादेशो भवति. केभ्यः धातुभ्यः अस्यति इति धातुः, वक्ति इति धातुः, ख्याति सर्वमपि अत्र स्तिपा निर्देशः कृतः. धातूनां निर्देशः स्तिपा कृतम्. अस्यति इत्युक्ते अस् धातुः. असु क्षेपणे इति धातुः. क्षेपणं मीन्स् टु थ्रोइंग अवे. वक्ति वच परिभाषणे अथवा ब्रूई ब्रुवः वचिः इति ब्रूधातोः आत्मने भ्रूधातोः आर्धधातुकेषु परेषु वच् इति आदेशो भवति. दट् वच् आल्सो कैन बी टेकन हियर. शुद्ध धातुः वच् कैन बी टेकन और ब्रू इत्यस्य आदेशः वच् आल्सो कैन बी टेकन. ख्याति ख्या प्रकथने इति धातुः. प्रकथनं मीन्स् लाउडली डिक्लेरिंग. अथवा ख्या इत्यस्य चक्षिणः ख्याय् इति सूत्रेण चक्षिण् धातोः ख्या आदेशः अपि अत्र स्वीकर्तुं शक्यते. देन् अगेंस्ट दीस् थ्री धातुस् च्लेहे कर्तरि च्लेहे अंग आदेशो भवति. नाउ वी विल टेक अप वन बाय वन. We are going to take up this anga in the coming sutra also. Pusadi Jyutadi Luditaha Parasmayi Padeshu Ang Chlehe Ang iti 55th sutra we are going to take up. That is in Parasmayi Padi. There also this Adi Jyutadi iti, that Jyutadi dhatushu, this as dhatu also is there. Now we are iti pusadi punargrahanam atra yadyapi as dhatuhu vachi dhatuhu ख्या धातुः परस्मैपदिनः अस् धातोः उपसर्गात् परे विभाषया आर्धधातुकं भवति. उपसर्गात् अस्यति ऊह्योः वा वचनमिति वार्तिकेन उपसर्गपूर्वक अस् धातोः आत्मनेपदमपि भवति. So we have taken up
we are going to take it here, even though this particular dhatu is appearing again in another sutra where ang is already ordained. We have taken up here for getting ang in the case of Atmanepadi. Paripurvaka asyatehe udaharanam svikurmaha. Pari upasarga purvaha as dhatuhu. Pari plus as. Adagamaha lunglakaraha. Atra as dhatuhu ajanta ajadi dhatuhu. Atra atagamaha bhavati. Atagamaha and then as dhatuhu. Pari we will see afterwards. Adagamaha as dhatuhu. Ang pratyayah. Atra atmanepadi swikutam iti krutva pradhamaikavachane atmanepadeshu ta iti pratyayah. So here asyatehe thuk iti thugagamo bhavati. Asyatehe thuk iti sutrena as dhatoho thugagamaha. So here in this dhatu as, thugagamaha has to be created. That is sakaranantaram thakaraha. As will become asth. Pari adagamaha. Pari plus a sth. Ang plus ta. Paryasthata iti rupam bhavati. Paripurvaka as dhatoho thugagama kritam chet asthu bhavati. Paryasthata will be the anga vihita rupam. What does it mean? Concluded ichartha. Terminated. Or pari means inversion also we can say. Inverted in position. Paryasthata iti ekavachana rupam atmanepadi. Paryasthetam paryasthanta iti trini rupani. Now we will take up the next dhatu, vakti, vacha paribhashane. Angi prachaye pare ekam vishesha karyam vartate atra. Vacha iti sutram. Vacha angi. Angi iti anuvartamane. Vacha iti sutram. Nama mit. Mitta agamaha. So, vidu acho antyat paraha iti sutrena vachityasya agamaha. That means ukaraha. Vakarad anantaravarti akarat param bhavati. Va u cha bhavati. Then we will take up the prakriya. Pradhamam adagamaha at. Then dhatu. Dhatoho iti agamaha. Va u cha. Tasmat ang. And then ta. Ta is the thing prachayaha. So va u cha will become voch. Avoch plus a plus t. Avochat iti rupam bhavati. Avochat means it was talked, it was told. Avochat iti prathama purusha ekavachana rupam. Avochat, avochatam, avochan iti prathama purusha trini rupani. Vachi dhatoho atra ang krute. Kya dhatuhu lungi ang bhavati. Chlehe ang. Upasarga purvakam svikurmaha. Kya api. Samanyena ह्या धातुः उपसर्ग पूर्वकमेव उपयुज्यते. आङ् इति उपसर्गः आख्या. अत्र आङ् will keep it separately. We can add in the end. At आगमः ख्या धातुः तस्मात् आङ्. तस्मात् तिप् इतश्च इति त. आतो लोपः इति च इति सूत्रेण अत्र आकारस्य ख्या इति आकारस्य लोपः. तस्मात् अकारः.
A, we will take up the rupa of kya. A adagamaha, kya will become kya plus t, ang plus t. Akhyat bhavati. If you add a upasarga also, akhyat bhavati. Akhyat means he commented, he loudly proclaimed. Akhyat, akhyatam, akhyan iti prathama purushe trini rupani. This sutram also, it was told kartari is anurutta matra. So karmani etad karyam na bhavati. Karmani sije eva bhavati, ang na bhavati. Karmani lungi siche eva bhavati. Then we will take up the same thing, paripurvaka asudhatuhu, pari, upasargaha, ajadehe adagamaha, pari, at, as, idpurva, sichi, and ta. Paryasishta iti rupam bhavati. Pari plus adagamaha, pari plus a parya bhavati, asudhatoho, it, ikara purvam sakaraha, sakarasya sakaro bhavati, ishra bhavati, tasmat ta, ta iti tang prachayaha. Sakarasya sakaraha bhavati, sakarat takaraha, stutvam, takarasya takaraha desho bhavati, paryasishta iti rupam bhavati. Paryasishatam iti dvivachana rupam. Paryasishatam gavau vatsena iti vakya udaharanam. Paryasishatam ityukte, what is the meaning? Vatsena gavau paryasishatam. Vatsa means calf. The two cows had been thrown about by the calf. Paripurvaka asudhatuhu, thrown about. We will go to the next sutra. Anga prakarane, next sutra. Lipi sichi hwascha. Lungi chlehe angadeshaha. Lipi sichi hwa. These are dhatunam nirdeshaha. These are three dhatus. Lipa upadehe. Upadeha means anointing. Sicha charane. Sinchati, sinchate, watering, making it wet, sprinkling water, ichadi arthaha. Hwaha iti uktam atra. Atra hwa ichasya panchami, hwaha. The original dhatu is hve. Hve spardhayam, challenging for fight. Hve ichasya ekarantatvam. Adecha upadeshe asiti iti sutrena atra atvam bhavati adeshatvena. Hve becomes hva. Etebhya lip sichi hva iti dhatubhya parasya chlehe angadesho bhavati iti sutrartha. We will take up the examples. Lip dhatuhu. Adagamaha at lip ang iti chlehe ang bhavati. At lip ang plus t. Alipat. Anointed ichartha. Atra lip ichasya upadha gunaha na bhavat. Kena karanena ang iti krutam. Nimitvat guna nishedhaha. Alipat ichukte anointed ichartha. Sichi. Same prakriya. Adagamaha sichi dhatuhu ang prachayaha chlehe angadeshaha t. Asichat. Atrapi nitvat guna nishedhaha. Sprinkled water, soaked with water ichartha. This one. Hve dhatu has become hva. Generally, it is also used with ang purvaka upasargena. Ahvanam ichadi. Ang purvaka hva. Adagamaha ang purvaka hva dhatuhu
अत्रापि ह्वा इत्यस्य आतो लोपः इति आकारस्य लोपो भवति तर्हि आङ् पूर्वक ह्वा धातुः आङ् विल् सेपरेट् अट् प्लस् ह्वा प्लस् अङ् प्लस् त ह्वा इत्यस्य आतो लोपः ह्व प्लस् आ ह्वा भवति आह्वत् इति रूपं भवति अह्वत् इति रूपं भवति अडागमेन आ प्लस् अह्वत् आह्वत् आह्वत् मीन्स् इन्वैटेड् फॉर फाइट आत्मनेपदेषु अन्यतरस्यामिति अनन्तरसूत्रम् अत्र उत्तरसूत्रे लिप् सिच् ह्वा इति एतेषामेव अनुवृत्तिर्भवतु इतः पूर्वसूत्रे अस्यति ख्याति इति तेषाम् अनुवृत्तयः मा भूः इति चिन्तनेन अत्र लिपि सिचि ह्वा इति इंस्टेड ऑफ एडिंग इन द लास्ट सूत्र अत्र पृथक् योगः कृतः पृथक् योगः उत्तर सूत्रार्थम् Now we will go to the next sutra 3154 आत्मनेपदेषु अन्यतरस्याम् लिपि सिचि ह्वा will continue here अनुवर्तते चिलेः अङ्गादेशः अन्यतरस्याम् भवति परस्मैपदेषु उक्तम् असिचत् अलिपत् आह्वत् इति परस्मैपदप्रत्ययानाम् उदाहरणानि आत्मनेपदेषु चिलेः अङ्गादेशः विभाषा भवति एतेभ्यः धातुभ्यः इति सूत्रार्थः लिपि सिचि ह्वा आत्मनेपदेषु परतः चिलेः अङ्गादेशो भवति अन्यतरस्याम् तेषाम् आत्मनेपदत्वं कथम् इत्युक्ते स्वरितनितः इति अत्र ञित् इति अत्र अनुबन्ध अस्ति इति कृत्वा आत्मनेपदमपि भवति परस्मैपदमपि भवति नौ वी आर गोइंग टू कंसिडर दी आत्मनेपद रूपाणि ओनली लिप् धातुः आत्मनेपदे तस्य पूर्वं परस्मैपदे अलिपत् सेम कार्यास् आर देयर हियर अंग इज देयर सो इफ यू टेक दी आत्मनेपद प्रत्यय इट विल बिकम अलिपत we will take the prakriya also in detail adagamaha lip then ang plus ta alipata iti rupam यदि विभाषा भवति किल अंगादेशः विभाषा भवति पक्षान्तरे सिच् एव भवति अडागमः लिप् सिच् प्लस् ता अत्र लिप् इति पकारः अनन्तरं सकारः अनन्तरं तकारः झलो झलि इति सूत्रेण अत्र मध्यस्थ सकारस्य लोपः भवति झलः अनन्तरस्य सकारस्य झलि परे लोपः भवति इति सूत्रेण झलो झलि इति सूत्रेण सकारलोपः आ अडागमः आ लिप् प्लस् सकारः ड्राप्ड ता अलिपता इति रूपम अलिपता इज वन रूपम अलिप्ता इज अनदर रूपम अलिपता इज अंग पक्षे अलिप्ता इति सिच् पक्षे अत्रापि लोपस्य स्थानिवद् भावात् गुणः न प्रसज्यते किन्तु लिङ् सिचौ आत्मनेपदेषु इति कित्वात् गुणनिषेधो भवति Now we will take up sich प्रत्ययः sich धातुः अंजि परे असिचत् अडागमः sich प्लस् अंग प्लस् ता असिचत् अंग अडा अंग भावः भावे असिचत् असिचत इति रूपम् तस्य अभावे सिजेव आ अडागमः धातुः सिच् इस् धातुः देन् अत्र प्रत्ययोऽपि सिच् एव
सिच् इज धातु एंड देन सिच् सिच् स प्लस ता अत्रापि झलो झलि इति मध्यस्थ सकारस्य लोपः पूर्ववत् कित्वं गुणनिषेधः असिचत् असिच् प्लस ता अत्र सिच् प्लस स प्लस ता इति स्थिते सकारस्य लोपः सिच् प्लस ता अत्र चोः कुः इति सूत्रेण चकारस्य ककारो भवति असिक्त इति रूपम् असिक्त मीन्स सेम मीनिंग वाटर्ड ह्वा इति धातुः अत्र अंगादेशे कृते पूर्ववदेव प्रक्रिया अ ह्वा प्लस अ अंग प्लस ता आतो लोपः आह्वत इति रूपम् आह्वत इति रूपम् अंग इत्यस्य अभावे सिच् एव भवति आ ह्वा प्लस स प्लस ता आह्वास्त इति रूपं भवति आह्वत इति अंग पक्षे अंग अभावे सिच् पक्षे आह्वास्त इति रूपम् नौ वी विल टेक द नेक्स्ट सूत्र अंग प्रकरणे पुषादि द्युताद्यल्रुतितः परस्मै पदेषु पुषादि द्युताद्यल्रुतितः परस्मै पदेषु च्लेः अंग इति अनुवर्तते सन्धिविभागः कृतं चेत् सन्धिविभागः कृतश्चेत् पुषादि द्युतादि रुदितः पुषादिगणे ये पुषादि इत्युक्ते गणान्तर्गत उपगणः पुषादि पुष् धातुः दिवादि गणे वर्तन्ते तत्र उपगणत्वेन पुषादिः पुषादि धातुभ्यः द्युतादि धातुभ्यः द्युतादयः भूवादिगणे अत्र उपगणः वर्तते द्युतादयः तेभ्यः ऋदितः ऋदितः मीन्स् ऋकारः इत् येषां धातूनां लृ फॉर एग्जाम्पल गम्लृ गतौ शक्लृ शक्तौ आप्लृ व्याप्तौ इत्यादयः लृ इति अत्र इत् तेभ्यश्च परस्मैपदेषु च्लेः अंगादेशो भवति पुषादिभ्यः धातुभ्यः द्युतादिभ्यः धातुभ्यः रुदित् इति धातुभ्यः परस्य च्लेः परस्मैपदेषु परेषु अंगादेशो भवति इत्यर्थः नाउ वी विल टेक अप द प्रक्रिया एंड आल्सो द एग्जांपल्स पुष धातुः पुष पुष्टौ पुष पुष्टौ इट मीन्स टू नरिश और टू प्रोटेक्ट पुष धातुः पुषादिगणे वर्तते अडागमः पुष् इति धातुः च्लेः अंग प्रत्ययः त इति इतश्च इति ति इत्यस्य त अत्र नित्वात् गुणनिषेधः उपधागुणस्य निषेधः अ पुष् प्लस आ त अपुषत् अपुषत् मीन्स he has nourished he had nourished he had protected इत्यर्थः तस्मिन् एव गणे शुष् धातु वर्तते शुष शोषणे टू बिकम ड्राई शुष्यति इति लट्लकार रूपम् अत्र अडागमः शुष् धातुः अंग प्रत्ययः ति इतश्च इति त आ शुष् आ शुष् आ त आशुषत् अत्रापि नित्वात् अंग इति नित्वात् उपधागुणः निषेधः द्युतादिगणे वी विल टेक टू धातुस् द्युत दीप्तौ इति धातुः दीप्तिः मीन्स शाइनिंग प्रकाशः द्योतते इति रूपम्
स्वित वर्णे गेटिंग वाइटेंड गेटिंग प्यूरिफाइड इत्यर्थः एताभ्याम धातुभ्यामपि च्लेः अंगादेशो भवति विल टेक अप द प्रक्रिया पूर्ववतेव अडागमः द्युत अंग प्रसुत अद्युतत् अत्रापि उकारस्य गुणः न भवति अंग इति ज्ञित्वात् स्वित धातुः अ अडागमः अ स्वित धातुः च्लेः अंगादेशः तस्मात् त इति तिङ् प्रत्ययः अश्वितत् इति रूपं भवति अत्रापि स्वित् इत्यस्य स्वी इत्यस्य इकारस्य गुणः न भवति अंग इति कारणेन नित्वात् नौ विल टेक अप रुदितः धातवः ऋकारः उत् यस्य ऋकारः इत् यस्य रुदितः गम्लृ गतौ टू गो अडागमः गम् प्लस अंग प्लस त अ गम् प्लस अ त अगमत अगमत मीन्स ही वेंट शक्लृ शक्तौ अडागमः शक् प्लस अंग प्लस त अशकत he became fit for that शक्त्यर्थक धातुः आप्लृ व्याप्तौ आप इति धातुः अडागमः आप अंग प्लस त आपत् इति रूपम् एतत् परस्मैपदेषु एव उक्तम् आत्मनेपदेषु अंग न भवति उत्सर्गः सिच् एव भवति we will take the example of vipurvaka dhyuta dhatuh v is the upasarga generally this is taken with vipurva v plus adagamah dhyut idagama sahita sakarah sichi ta laghupada gunah vi adyotishta iti rupam bhavati अत्र गुण निषेधस्य कारणं नास्ति तर्हि लघुपद गुणः भवति द्युत द्योत् भवति अद्योतिष्ठ विपूर्वकं व्यद्योतिष्ठ इति रूपम् लुट प्रतिघाते इत्यपि अत्र उदाहरणत्वेन दीयते अडागमः लुट् इकार सहित सिच्चि ता अलोटिष्ठ लुट प्रतिघाते प्रतिघातं मीन्स टू स्ट्राइक डाउन टू नॉक डाउन to roll on the ground alotista iti rupam so with these few sutras we'll come to our refrain in this class with the shanti mantra om sahanavavatu sahanau bhunaktu saha viryam karavavahai तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति शांति शांति।